क्रीं कालिके स्वाहा। ॐ क्लीं क्लीं कामाख्याय क्लीं क्लीं नमः। ॐ तवः प्रत्यङ्गिरायै नमः। ॐ प्रत्यङ्गिरे कृते तव साधकस्य सर्वशत्रुं दारय दारय हन हन मथ मथ पच पच धम धम सर्वदुष्टान् ग्रस ग्रस पिब पिब। ॐ टं टं हुं हुं दष्टाकरालिके मया कृततन्त्रमन्त्ररक्षणं कुरु कुरु। परकृतमन्त्रतन्त्र जन्त्र विषनिर्विषं कुरु कुरु। शस्त्रास्त्राभिचारिक सर्वोपद्रवादिकं येन कृतं कारितकारयितं कुरुते कारयिते करिष्यति कारयिष्यति तान् सर्वान् हन हन प्रत्यङ्गिरे कृते त्वं रक्ष रक्ष तव साधकमां सपरिवारकं रक्ष रक्ष्यं स्वाहा।